नमस्ते नाथ भगवन् शिवाय गुरुरूपिणे विद्यावतार संसिद्ध्यै स्वीकृतानेक विग्रह नवाय नवरूपाय परमार्थस्वरूपिणे सर्वाज्ञानतमो भेदभानवे चिद्घनायते स्वतंत्राय दयाक्लुप्त विग्रहाय शिवात्मने परतंत्राय भक्तानां भव्यानां भव्यरूपिणे विवेकिनां विवेकाय विमर्शाय विमर्शिनां प्रकाशानां प्रकाशाय ज्ञानिनां ज्ञानरूपिणे पुरस्तात् पार्श्वयोः पृष्ठे नमस्कुर्यामुपर्यथः सदा मच्चित्तरूपेण विधेहि भवदासनम् त्वत्प्रसादादहं देव कृतकृत्योऽस्मि सर्वदा माया मृत्युमहापाशात् विमुक्तोऽस्मि शिवोऽस्म्यहम् प्रातः प्रभृति सायान्तं सायादिप्रातरं ततः यत्करोमि जगन्नाथ तदस्तु तव पूजनम् इत्येवं पञ्चभिः श्लोकैस्तुवीतयतमानसः प्रातः प्रबोधसमये जपात् सुदिवसं भवेत्।